ओम नमो नारायणाय नमः। आज आप दिव्य नारायण स्तोत्राणी स्त्रोत श्रवण करने वाले हैं। भगवान विष्णु सृष्टि के पालनकर्ता माने जाते हैं और उनका यह स्त्रोत उनकी कृपा पाने के लिए विशेष माना जाता है। जिन लोगों को पितृबाधा होती है, नकारात्मक ऊर्जाओं के शिकार होते हैं, घर में दारिद्रता होती है, मैली बाधाएं होती हैं, ऐसे व्यक्तियों को नारायण स्तोत्राणी स्त्रोत का पाठ करना चाहिए या श्रवण करना चाहिए। ऐसा करने से भगवान की कृपा तो मिलती है, समस्त प्रकार की दारिद्रता दूर होती है, नकारात्मक शक्तियों से मुक्ति मिलती है, रोग दोष ग्रह बाधा शांत होती है। चलिए श्रवण करते हैं लगातार नारायण स्तोत्राणी और भगवान श्री हरि विष्णु की कृपा प्राप्त करते हैं। श्री नारायण स्तोत्राणि ब्रह्मादिकृतं श्री नारायण स्तोत्रम ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरवलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमालाविभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुवुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः। ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांस कलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलाकलांस कलया भूतास्त्वक्तो निरञ्जन। शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्दरूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः। धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं। ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः। इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायण स्तोत्रं सम्पूर्णम्। ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय। श्रीनारायण स्तोत्राणि ब्रह्मादिकृतं श्रीनारायण स्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूर
रत्नकेयूरबलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमाला विभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुभुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांसकलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलाकलांसकलया भूतास्त्वक्तो निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्दरूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरबलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमाला विभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुभुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच
उवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांस कलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलांस कलया भूतास्त्वक्तो निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्द रूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरवलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमालाविभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुबुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांस कलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलांस कलया भूतास्त्वक्तो निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्द रूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः
विचक्षणैः वेदे निवर्चनीयं यत्तन् वक्तुं च कः क्षमः यस्य सम्भावनीयं यद् गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट् श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम्। ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय। श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरवलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमाला विभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुबुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांस कलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलाकलांस कलया भूतास्त्वक्तो निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्दरूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन् वक्तुं च कः क्षमः यस्य सम्भावनीयं यद् गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट् श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम्। ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय। श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरवलय
केयूरबलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमाला विभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुभुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांसकलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलांसकलया भूतास्त्वक्तो निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्दरूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरबलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमाला विभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुभुः परया भक्त्या
भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांस कलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलाकलांस कलया भूतास्त्वक्तु निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्द रूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरवलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमालाविभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुबुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांस कलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलाकलांस कलया भूतास्त्वक्तु निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्द रूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः
स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय श्रीनारायणस्तोत्राणि ब्रह्मादिकृतं श्रीनारायणस्तोत्रं ते मनोयायिनः सर्वे सम्प्रापुस्तं मनोहरं हरेरन्तः पुरगत्वा ददृशुः श्रीहरिं पुरः रत्नसिंहासनस्थं च रत्नालङ्कारभूषितं रत्नकेयूरवलय रत्ननूपुरशोभितं रत्नकुण्डलयुगमेन गण्डस्थलविराजितं पीवस्त्रापरिधानां वनमाला विभूषितं शान्तं सरस्वतीकान्तं लक्ष्मीधृतपदाम्बुजं कोटिकन्दर्पलीलाभं स्मितवक्त्रं चतुर्भुजं सुनन्दनन्दकुमुदैः पार्षदैरूपसेवितं चन्दनोक्षितसर्वाङ्गं शरत्नमुकुटोज्ज्वलं परमानन्दरूपं च भक्तानुग्रहकातरं तं प्रणेमुः सुरेन्द्राश्च भक्त्या ब्रह्मादयो मुने तुष्टुभुः परया भक्त्या भक्तिनम्रात्मकन्धराः परमानन्दभारार्ताः पुलकाङ्कितविग्रहाः ब्रह्मोवाच नमामि कमलाकान्तं शान्तं सर्वेशमच्युतं वयं यस्य कलाभेदाः कलांसकलयासुराः मनवश्च मुनीन्द्राश्च मानुषाश्च चराचराः कलांसकलया भूतास्त्वक्तो निरञ्जन शङ्कर उवाच त्वामक्षयमक्षरं वा राममव्यक्तमीश्वरम् अनादिमादिमानन्दरूपिणं सर्वरूपिणम् अणिमादिकसिद्धीनां कारणं सर्वकारणं सिद्धिज्ञं सिद्धिदं सिद्धिरूपं कः स्तोतुमीश्वरः धर्म उवाच वेदे निरूपितं वस्तु वर्णनीयं विचक्षणैः वेदे निवर्चनीयं यत्तन्वक्तुं च कः क्षमः यस्य सम्भावनीयं यद्गुणरूपं निरञ्जनं तदतिरिक्तं स्तवनं किमहं स्तौमि निर्गुणं ब्रह्मादीनामिदं स्तोत्रं षट्श्लोकोक्तं महामुने पठित्वा मुच्यते दुर्गात् वाञ्छितं च लभेन्नरः इति श्रीब्रह्मवैवर्ते ब्रह्मादिकृतं श्रीनारायणस्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय ॐ नमो नारायणाय ॐ नमो नारायणाय